इयम् आकाशवाणी सम्प्रति सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः अयम् संजय दत्त सतीहि मुख्य वार्ताः प्रधानमन्त्री कौशल विकास योजनायाः तृतीय चरणः अद्य अशेषे हि देशे 600 जनपदेषु प्रारप्स्यते। प्रधानमन्त्री नरेन्द्र मोदी प्रारम्भः उद्यम भारतान्ताराष्ट्रिय शिखर सम्मेलनम् इत्यत्र अन्तर्जाल माध्यमेन सहभागितां करिष्यति। श्वः भविता मोदिनः सम्बोधनम्। विश्वस्य बृहत्तमं कोविड 19 इति संक्रमण प्रतिरोधी सूच्यौषधाभियानम् श्वः अशेषे हि देशे समायोक्ष्यते। कोविड 19 संक्रमणात् प्रत्यवाप्तिमिति 5.2% अस्ति संजाता। अपि च क्रीडा वार्तायाम् ऑस्ट्रेलिया भारतं चान्तरा अनुवर्तमानायाः निकषस्पर्धा श्रृंखलायाः चतुर्था क्रीडा प्रचलति साम्प्रतम्। अधुना यावत् ऑस्ट्रेलिया दलेन क्रीडकद्वयस्य हानिपुरस्सरं 39 धावनांकाः अस्ति समधिगताः। प्रिय श्रोतारः, कोविड 19 इति वैश्विक संक्रमणं विरुध्य भारतं ऐक्य भावनया युध्यते। भवन्तोऽपि अस्माभिः साकं उपायत्रयं स्वीकुर्वन्तु। मुखनासिकाच्छादनं स्वीकुर्वन्तु, सामाजिक दौर्यानुपालनं परिपालयन्तु, अपि च पाणिपादं यथोक्त रीत्या प्रक्षालयन्तु इति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री कौशल योजनायाः तृतीयः चरणः अशेषदेशस्य 600 जनपदेषु समारप्स्यते। कौशल विकासोद्यमिता मन्त्रालयद्वारा देशस्य 600 जनपदेषु समारप्स्यमाणे अस्मिन् तृतीये चरणे नवयुगः कोविड सम्बद्ध कौशलञ्च इत्येतयोः विषययोः सबलम् अवधानं प्रदीयते। प्रधानमन्त्री कौशल विकास योजनायाः अस्मै तृतीय चरणाय एतदार्थिक वर्षाय 9.48 लाख करोड़ रूप्यकाणि व्ययीक्रियन्ते इति। यैः लक्षशः प्रशिक्षुणां प्रशिक्षणं परिकल्प्यते। 29.7 लाख प्रधानमन्त्री कौशल केन्द्राणि, एतद् योजनेतर प्रशिक्षण केन्द्राणि, कौशल भारतान्तर्गतं 200 संख्याकानि भारतीय प्रौद्योगिक संस्थान केन्द्राणि च अत्र सम्भूय सुदृढं सेतुं विनिर्मान्ति इति। प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य परान्तर्जालीय माध्यमेन उद्यमिभिः समं सहभागितां करिष्यति। केन्द्रीय वाणिज्योद्योग मन्त्रालय द्वारा समायोज्यमाणे अस्मिन् प्रारम्भ उद्यम भारतान्ताराष्ट्रिय शिखर सम्मेलनम् इत्याख्ये समारोहे श्वः प्रधानमन्त्रिणः नरेन्द्र मोदिनः सम्बोधनं भविता। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः अद्य शिखर सम्मेलनमिदं समुद्घाटयिष्यते। अवधेयं तथ्यमिदं यत् शिखर सम्मेलनमिदं प्रधानमन्त्रिणो नरेन्द्र मोदिनो बिम्स्टेक इति बहुउद्देशीय प्रौद्योगिकार्थिक सम्मेलनस्य पुनः स्मारणपूर्वकं विद्यते। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्य श्रव्य परान्तर्जालीय माध्यमेन विश्वस्य बृहत्तमं कोविड 19 संक्रमण प्रतिरोधी सूच्यौषध प्रयोगाभियानं समारप्स्यते। सूच्यौषध प्रयोगाभियानमिदं अशेषे हि देशे समायोक्ष्यते। राज्येष् केन्द्रशासित प्रदेशेष् च देशव्याप्यभियानाय 6.3 लाख संख्याकानि केन्द्रेष् समवधानतापरम् इदम् अभियानं समारप्स्यते इति। कोविड 19 इति वैश्विक संक्रमणात् अशेषे हि देशे 44.1 लाख करोड़ संख्याकाः जनाः स्वस्थीभूताः। अनेन सहैव अस्मात् संक्रमणात् प्रत्यवाप्तिमिति 5.2% यावत् संवृत्ता। विगते अहोरात्रे 17.5 लाख संख्याकाः जनाः पूर्णतया स्वस्थीभूताः। इदानीं संक्रमणमानांकः प्रत्यहनि 18 लाख न्यूनायते इति वार्ताः।